ओम यां मेधां देवगणाः पितरश्चोपासते तया माम् अद्य मेधयाग्ने मेधाविनं कुरु। गुरु ब्रह्मा गुरु विष्णु गुरुरेव महेश्वर गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तं वन्दे गुरुपरम्पराम्। अभिमन्यः सुरसरस्वती भाण्डागारस्य रक्षणे पोषणे च तत्परः व्यासश्रीपरिवारस्य सम्माननीयाः सदस्याः भारतमातुः योग्यतमदायादाः संस्कृतपरिवारस्य वरिष्ठाः विद्वांसः श्रद्धेयाः गवेषकाः अस्माकं इयं महती यात्रा भवद्विधानां विदुषां श्रद्धास्पद पुष्पैः एव अनुदिनं संवर्धते जनानां मनसि च स्वतन्त्रं स्थानं सृजति। अस्तु अस्माकं शास्त्रयात्रायाम् इदानीं शब्दशास्त्रस्य चर्चा चलति। प्रायशः मार्गस्य अन्तिमपर्याये वयं स्मः। व्याख्यानत्रयानन्तरं पुनश्च मार्गपरिवर्तनं भविष्यति। अद्य अस्माकं सौभाग्यात् शब्दशास्त्रस्य धुरिणः अर्थशास्त्रस्यापि धुरिणः रसशास्त्रस्य धुरिणः आचार्याः बनमाली विश्वाल महोदयाः प्रायशः संस्कृत जगतः सर्वेषां प्रियतमाः आचार्याः अद्य सौभाग्यात् समागताः सन्ति। व्याकरणशास्त्रस्य गवेषणविषय संभावनाः इति विषयम् उररीकृत्य आचार्याणां व्याख्यानमद्य भविष्यति। तत्र सभाध्यक्षत्वेन पूर्वपरिचिताः अस्माकं समीसां गुरवः आचार्याः महोमहोपाध्यायाः हरे कृष्ण सत्पथिवर्याः समागमिष्यन्ते। आचार्याः किशोरचन्द्र पाढिवर्याः न केवलं भारतस्य अपितु विश्वस्य वरिष्ठाः शाब्दिकाः समीक्षकत्वेन अपि योगदानं करिष्यन्ति। संयोजकत्वेन युवविद्वांसः आचार्यः प्रियव्रत मिश्र महोदयाः अपि अस्माभिः सह संयुक्ताः सन्ति। स्वागतिकत्वेन समागताः सन्ति रायगंज विश्वविद्यालयस्य आचार्यः प्रशांत कुमार महलावर्याः। नान्दीपाठाय सन्नद्धाः सन्ति तिरुपतीयाः वैदिकाः। सद्य विद्यावारिधिफल समाप्ताः आचार्याः दुर्गाशरणरथ महोदयाः। अन्येपि बहवः विद्वांसः प्रायशः भारतवर्षस्य विभिन्नेषु कोणेषु आसामतः गौरीशंकर महोदयाः समागताः सन्ति। अहमदाबाद गुजरात डॉक्टर रीता महोदयाः सन्ति। अस्माकं हरियाणातः धनंजय भंज महोदयाः सन्ति। देवव्रत सरकार प्रमुखाः एव आचार्याः सन्ति। पश्चिमबंगात् अपि बहवः विद्वांसः सन्ति। तिरुपतितः सन्ति, बिहारतः सन्ति आचार्याः समागताः। सर्वेषां समवायेन अयं कार्यक्रमः एव प्रचलिष्यति। अस्माकं प्रमुखाः आचार्याः हरे कृष्ण सत्पथिवर्याः समागताः सन्ति। तेषाम् आदेशानुसारेण इदानीं कार्यक्रमस्य अग्रेसारणाय अहम् अनुरुन्धे प्रियव्रत मिश्र महोदयाः कार्यक्रमम् अग्रे सारयन्तु।
योऽन्तः प्रविश्य ममवाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यं। कलयतु कुशलं नः कोऽपि कारुण्यराशिः। नमः सदसे सदसस्पतये नमो नमः। हर्षप्रकर्षस्यावसरः यथा कार्यक्रमस्यास्य समन्वयकैः उक्तं महतीयं यात्रा अस्माकं व्याख्यानमालायाः। इयं यात्रा इदानीं व्याकरणघट्टे व्याकरणशृङ्खलायां प्रवर्तते। तत्र च प्रायशः 18 व्याख्यानानि एतावता व्याकरणशास्त्रमाश्रित्य इतः परं व्याकरणशास्त्रीय शोधविषये भूयासुः इति मनसि निधाय अस्माभिः प्रार्थिताः सन्ति स्वनामधन्याः आचार्याः, प्राच्यार्वाचन विद्यापारङ्गताः आचार्याः, समेषामपि श्रेष्ठाः आचार्याः प्रोफेसर बनमाली विश्वाल महोदयाः। प्रसङ्गेऽस्मिन् तेभ्यः प्रणामाञ्जलिं निवेद्य कार्यजातस्य आधारभूताः गुरुकल्पाः समेषामपि नमस्याः चरणदक्षाः आचार्याः प्रोफेसर हरेकृष्ण शतपथिवर्याः अस्याः अध्यक्षाः प्रत्यहम् अस्मान् मार्गं दर्शयन्ति एतादृश सारस्वतकर्मणि इति कृत्वा तेषां च पादपङ्कजयोः प्रणामाञ्जलिं विनिवेद्य स्वागतिकत्वेन उपस्थितवद्भ्यः आचार्येभ्यः अस्मदग्रजेभ्यः प्रशान्तकुमार महलावर्येभ्यश्च प्रणामाञ्जलिं विनिवेदयन् आचार्याः प्रतिरविवासरं संस्थाय अस्मान् संवर्धयन्ति, प्रोत्साहयन्ति, शास्त्रमार्गे सञ्चरितुम् अस्मान् प्रेरयन्ति इति कृत्वा तेभ्यः समेभ्योऽपि वरिष्ठेभ्यः आचार्येभ्यः प्रणामाञ्जलिं विनिवेदयन् संकल्पकेभ्यः आचार्येभ्यः अलङ्कारशास्त्रनिष्णातेभ्यः येभ्यश्च प्रसङ्गेऽस्मिन् प्रणामाञ्जलिं निवेद्य अन्येभ्यश्च उपस्थितेभ्यः यथामान्यं तदाय दुर्गाशरण रथवर्यान् सद्य विद्यावारिधि प्राप्त यशस्कान् ज्ञान अनुरुन्धे यद् वैदिकमङ्गलेन सभामिमाम् आरभन्तामिति। श्री गुरुभ्यो नमः। हरिः ओम्। धान्योमसि धीनुहि देवान् धीनुहि यज्ञं धीनुहि यज्ञपतिम् धीनुहि मां यज्ञन्यम् तवो दानाय तवा व्यानाय तवा दीर्घामनुप्रसीतिमायुषे धाम देवो वस्सविताः प्रतिगृह्णातु हिरण्यपाणिरच्छिद्रेण पाणिना चक्षुषे तवामहीनां पयोऽसि वेदोऽसि वेदयेन त्वं देव वेददेवेभ्यो वेदो हवः तेन मह्यं वेदो हवः। हरिः ओम्। वैदिकं मङ्गलमाचरितवद्भ्यः दुर्गाशरण रथवर्येभ्योऽपि वयम् अत्र शुभकामनाः वितन्तनीमः। उपस्थितानां समेषां प्रमुखतः विश्वाल महोदयानां सभाध्यक्षाणाम् आचार्याणां हरेकृष्ण शतपथिवर्याणां स्वागतार्थम् अहम् अनुरुन्धे स्वागतिकान् आचार्यान् प्रशान्तकुमार महलावर्य। ओम नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्याम जगन्नाथाय ते नमः। महर्षि व्यासदेव राष्ट्रीय विद्या गवेषणा केंद्र पक्षतः समायोजिते शतज्ञानदीप व्याख्यानमालायाः व्याकरण शृङ्खलायाः
अद्य भवति 69 व्याख्यानं व्याकरण श्रृंखलायाः अद्य भवति 49तमं व्याख्यानम्। अद्य चर्चासत्रस्य सभापतयः किस् विश्वविद्यालयस्य अपि च तिरुपतौ अवस्थितस्य केन्द्रीय संस्कृत विश्वविद्यालयस्य कुलपतिचराः, इदानीं भुवनेश्वरे अवस्थितस्य किट् विश्वविद्यालयस्य अध्यात्म धर्म विद्या अध्ययन केन्द्रस्य अध्यक्ष रूपेण विराजमानाः अस्माकं समेषां गुरवः प्रातस्मरणीयाः आचार्याः हरेकृष्ण सत्पथी महोदयाः एते भारतमातुः वरपुत्रेषु अन्यतमः सन्ति। येषाम् आशीर्वादेन अयं कार्यक्रमः प्रचलति। तेषां गुरुवर्याणाम् अत्र अहं स्वागतं करोमि। अद्य अस्माकं महत् सौभाग्यम् अत्र ये आधारपुरुषाः सन्ति ते भवन्ति अस्माकं समेषां परिचिताः। उत्कलमातुः योग्यतमपुत्रेषु अन्यतमः देवप्रयागे अवस्थितस्य केन्द्रीय संस्कृत विश्वविद्यालयस्य रघुनाथ कीर्ति परिसरस्य व्याकरण विभागस्य विभागीय प्रमुखाः, प्रसिद्धाः कवयः, प्राबन्धिकाः, आचार्याः वनमाली विश्वाल महोदयाः। वस्तुतः इमे उत्कलीयाः उत्कल भाषायाम् एका लोकोक्ति वर्तते, चिह्न ब्राह्मणर पयिता दरकार हुए नहीं। तथैव एतेषां महोदयानां परिचयस्य आवश्यकता नास्ति। कथं? यतोहि इदानीं जे तावत् संस्कृत मातुः सेवां कुर्वन्ति मन्ये सर्वे एतान् महोदयान् जानन्ति एव। एतेषां विषये किं वा अहं वच्मि। एते महोदयाः व्याकरणे, वेदे, साहित्ये, धर्मशास्त्रे, दर्शने, विशेषतः आधुनिक संस्कृत साहित्ये, पाण्डुलिपि विज्ञाने, शोधविधौ एतेषाम् अव्याहता गतिः वर्तते। आंग्लो, हिंदी, संस्कृत, ओडिया, मराठी, बांग्ला भाषासु एतेषां महती दक्षता वर्तते। एतेषां महोदयानां बहवः ग्रन्थाः प्रकाशिताः सन्ति। विभिन्नैः पुरस्कारैः एते महोदयाः पुरस्कृताः सन्ति। मौलिक संस्कृत कविता संग्रहेषु एतेषां संगमेनाभिरामा, व्यथा, ऋतुपर्णा, प्रियतमा, वैलेंटाइन डे संदेशः, दारुब्रह्म, यात्रा प्रभृतयः कविता संग्रह ग्रन्थाः अन्यतमाः सन्ति। एतेषां मम कथनस्य उद्देश्यं मम अत्र ये तावत् शोधछात्राः सन्ति, ये तावत् गवेषकाः सन्ति तेषां कृते केवलं मम कथनं, यतोहि ते एतेषां महोदयानां ग्रन्थान् पठित्वा अवश्यमेव लाभान्विताः भविष्यन्ति इति हेतोः अहम् अत्र किञ्चित् कथयामि। लौकिक संस्कृत कथा संग्रहेषु नीरवस्वनः, बुभुक्षा, जगन्नाथचरितं, विजिगीषा अन्यतमाः सन्ति। अनुदित ग्रन्थेषु उत्कल भाषया वञ्च तुमे मो आयुषनै, कश्चित् कान्ता, पुनश्च यतोहि इमे बहुषु भाषासु दक्षाः सन्ति इति हेतुः बंगभाषया विरचितं रवीन्द्रनाथेन यद् रचितं लघुकथाम् आधारीकृत्य पत्रालयः अपि एतेषां वर्तते ग्रन्थः। प्रकाशितेषु शोधग्रन्थेषु कौण्डभट्टस्य समास शक्ति निर्णयः, द कॉन्सेप्ट ऑफ उपदेश इन संस्कृत ग्रामर, पतंजलि एज ए philosopher and grammarian, a new approach to philosophy of Sanskrit grammar, Orishan contribution to Sanskrit grammar and linguistic, एतदतिरिक्तं दृक्, कथासरित, पद्यबन्धादि बहु ग्रन्थानां सम्पादनम् इमे कृतवन्तः। मम समीपे नीरवस्वनः अपि च वैलेंटाइन डे संदेशः पुस्तकद्वयम् अस्ति। अहं छात्राणां कृते कथयामि, यदि अवसरः भविष्यति तर्हि नूनमेव पुस्तकद्वयम् अध्येतव्यं। तत्र कथं सरलया संस्कृतया
कविता भवितुमर्हति भवन्तः इतः ज्ञातुं पारयिष्यन्ति। बहुभिः पुरस्कारैः इमे पुरस्कृताः सन्ति। तेषु उत्तर प्रदेश संस्कृत संस्थान पक्षतः बाणभट्ट पुरस्कारेण इमे पुरस्कृताः। लखनऊ युवा साहित्य पुरस्कारम् अपि एतेषां समीपे वर्तते। पुनश्च अत्र उत्कल प्रदेशतः उपेन्द्र भंज पुरस्कारेणापि इमे भूषिताः सन्ति। अतः एतेषां विषये यदि अहं कथयामि तर्हि अहं समय अद्य न भविष्यति। अस्तु, अस्माकं महत् सौभाग्यम् एतादृशाः पण्डिताः अस्माभिः सह संयोजिताः सन्ति। इति हेतु तेभ्यो महोदयेभ्यो व्यासश्री परिवार पक्षतः अहं साधुवादं स्वागतं व्याहरामि। अस्माकं ये तावत् कार्यक्रमस्य आयोजकाः प्रसिद्धाः आलङ्कारिकाः प्रातः सदैव सुन्दरं श्लोकं प्रेषयित्वा अस्माकं दिनस्य प्रारम्भं कुर्वन्ति आचार्याः बुद्धेश्वर षडङ्गी महोदयाः। तान् आचार्यान् अहम् अत्र स्वागतं करोमि व्यासश्री परिवार पक्षतः। अस्माकं ये तावत् सञ्चालक महोदयाः युवा विद्वांसः प्रियव्रत मिश्र महोदयाः, ते अपि प्रसिद्धाः कवयः सन्ति। तान् अपि अत्र अहं स्वागतं करोमि। अत्र ये तावत् शोधछात्राः गवेषकाः अपि च ये तावत् सर्वे अतिथयः अत्र संयोजिताः सन्ति, सर्वान् अहम् अत्र स्वागतं करोमि। अद्य अस्माकम् आलोच्य विषयः वर्तते व्याकरण शास्त्रीय शोध संभावना। भवन्तः जानन्ति व्याकरण शास्त्रे गवेषणायाः परिभाषा भर्तृहरिणा प्रदत्तं। तत्र उपाय शिक्ष्यमाणानां बालानाम् उपलालना असत्ये वर्त्मनि स्थित्वा ततः सत्यं समीहते इति एवं प्रकारेण भर्तृहरिणा तत्र प्रतिपादितम्। अत्रैव गवेषणायाः तत्र परिभाषा वर्तते। यतोहि गवेषकः यदा गवेषणां करोति स आदौ न जानाति तस्य फलं किं भविष्यति इति। यथा कोऽपि बालकः किं करोति, विभिन्नैः उपायैः स बोधितः भवति। यदा स क्रन्दनं करोति तत्कृते क्रीडनकं दीयते, एवं प्रकारेण। तथैव असत्य वर्त्मनि स्थित्वा, अर्थात् यदा कोऽपि गणितज्ञः गणितं साधयति, स गणितस्य प्रकृतः कः मूल्यः कः तत्र मूल्यं स न जानाति, x इति रूपेण धृत्वा अग्रे प्रचलति। तथैव गवेषकः किं करोति, गवेषणायाः फलं किं भविष्यति इति स आदौ न जानाति, परन्तु अग्रे गत्वा गत्वा पुनः तस्य लक्ष्यं प्राप्नोति। तथैव अस्माकं व्याकरणशास्त्रे अपि गवेषणायाः लक्षणम् अत्रैव निहितमस्ति इति अहं मन्ये। पुनश्च शोधप्रबन्धे यथा तत्र बिब्लियोग्राफी लिखन समये कृतज्ञता वा बिब्लियोग्राफी लेखन समये किं वयं कुर्मः, यत्र वस्तुतः अहं किं करोमि, तत्र डेटादिकम् उद्धरणं करोमि, तत्र तेषां नामानि अपि अहम् उल्लेखं करोमि। तथैव यदि वयं परिभाषेन्दुशेखरादिकं ग्रन्थं पर्यालोचयामः वा अष्टाध्यायी ग्रन्थादिकं वयं पश्यामः, तत्र पाणिनिः अपि तेषां पूर्वाचार्याणां नामानि तत्र उल्लेखं करोति। अर्थात् शोध प्रक्रियायां कृतज्ञता ज्ञापनं भवति एका पद्धति। इति हेतुः व्याकरणे काः पद्धतयः सन्ति अस्मिन् विषये वयम् अद्य शृणुमः। अद्य अत्र कार्यक्रमे ये समीक्षकाः सन्ति ते भवन्ति श्री जगन्नाथ संस्कृत विश्वविद्यालयस्य कुलपतिचराः, प्रसिद्धाः वैयाकरणाः आचार्याः किशोरचन्द्र पाढी महोदयाः मन्यते आगमिष्यन्ति। इति हेतुः व्यासश्री परिवार पक्षतः अहं सर्वेषां कृते साधुवादं कृतज्ञतां व्याहृत्य पुनः अस्य कार्यक्रमस्य अग्रे प्रसारयितुम् अहं प्रियव्रत महोदयम् अनुरुन्धे। धन्यवादः। आचार्येभ्योऽपि वयम् अत्र स्वागतं व्याजिहीर्षामः।
यथा स्वागतिकैः उक्तं यद् व्याकरणशास्त्रीय शोधसम्भावना अर्हन्ति इति विषये अद्य चर्चा भविष्यति। तदर्थम् आचार्याः समागता एव सन्ति। अस्य सकलस्य कार्यजातस्य ये प्रमुखाः अस्माकं मार्गदर्शकाः, सकलजनस्य मार्गदर्शकाः आचार्याः, सर्वतन्त्र स्वतन्त्राः सभाध्यक्षाः प्रोफेसर हरेकृष्ण शतपथिवर्याः यत् अत्र मार्गं प्रदर्श्य अस्मान् कृतार्थयन्तु इति आचार्याः शतपथिवर्याः। भवतु अद्य अस्माकं परमं सौभाग्यं यत् बहुभाषा विशारदाः, बहुशास्त्र विशारदाः, विचक्षणाः तत्र प्रशासन कार्યેऽपि धुरिणाः, अभिज्ञतायामपि तत्र अनुभवे निपुणाः अस्माकं गाळ्पिकाः, लेखकाः, प्राबन्धिकाः प्रोफेसर बनवाळी बिस्वाल महोदयाः ते सम्प्रति देवप्रयाग परिसरे आचार्य रूपेण, मुख्याध्यापक रूपेण कार्यं कुर्वणाः सन्ति। ते अद्य अस्माकं मुख्य आधारपुरुषाः भवन्ति। तेषाम् अनुभवः सर्वत्र प्रशासने विद्यते तथा मौलिक रचना प्रसंगे अपि विद्यते। कल्पलेखने, कवितालेखने, प्रबन्धलेखने तथा गवेषणायामपि तेषां महान् ते स्वयमेव व्याकरणशास्त्रस्य धुरिणः विद्वांसः। अतः अहं चिन्तयामि समग्र भारतवर्षे त एव अस्य विषयस्य पुरुषाः भवितुम् अर्हन्ति। अतः अस्माभिः ते चिताः। ते अद्य यत् सम्भाषणं प्रदास्यन्ति तत् सम्भाषणम् अस्माकं सर्वेषाम् अनुसन्धातॄणां, सर्वेषां छात्राणां, जिज्ञासूनां व्यासश्री परिवारस्य सदस्यानां कृते उपादेयं भविष्यति। क्रमशः अस्माकं व्यासश्री परिवारस्य परिबृंहणं भवति, वृद्धिः भवति। बहवः छात्राः, अनुसन्धातारः रविवासरम् अधिकाधिकया एव योगदानं कृत्वा अस्मान् प्रोत्साहयन्ति। अस्माकं व्याकरणशास्त्रं तु सर्वैः ज्ञायते, सर्वश्रेष्ठं शास्त्रं भवति। अनुसन्धानस्य या सम्प्रति धारा प्रचलति नास्ति, अभिनवा धारा एव सञ्जाता। अभिनवा ट्रेंड, न्यू ट्रेंड ऑफ रिसर्च तत्र किं भवति न तत्र अस्माकं मल्टीडिसिप्लिनरी, इंटरडिसिप्लिनरी, ट्रांसडिसिप्लिनरी रिसर्च प्रचलति। तथा बहुषु विषयेषु कथं सम्मेलनं निरीक्षणं कर्तुम्, अनुसन्धानं कर्तुं शक्नुमः तदर्थमेव ट्रेंड धारा प्रचलति। नूतन जातीय शिक्षा अधिनियमे अपि, जातीय शिक्षा नीतौ अपि तथा व्यवस्था कृता। अतः व्याकरण शास्त्रम् एकं शास्त्रं भवति यस्य शास्त्रस्य न केवलं शास्त्रान्तरैः सम्पर्कः अपितु विज्ञानेन सह सम्पर्कः अपि विद्यते। विशेषतः कंप्यूटर साइंस, संगणक यंत्र विज्ञानेन सार्धं व्याकरणस्य महान् सम्पर्कः विद्यते। अस्माकम् एकम् आलोचना चक्रम् आसीत् यत् आगामी जेनरेशन पीढ़ी कृते यत् सुपर कंप्यूटर निर्माणं भवति तदर्थं व्याकरणस्य, पाणिनि व्याकरणस्य कीदृशी आवश्यकता विद्यते तत् विषये आलोचनं जातम्। अतः भवन्तः पश्यन्तु, हाईएस्ट सॉफ्टवेयर इति तत्र निर्माणारक प्रकरणस्य कथम उपयोगिता विद्यते काक महोदयैः बहुवारं प्रतिपादितम्। अमेरिका बहूनि शोधपत्राणि एव प्रकाशितानि। त एव
जर्मन विद्वांसः अमेरिका विद्वांसः व्याकरणेन सार्धं कंप्यूटर विज्ञानस्य व्याकरणेन सार्धं भाषा तत्त्वस्य व्याकरणेन सार्धं तर्कः विद्यते तद्विषये गवेषणां कुर्वन्ति। सर्वेभ्यः अहमपि अभिवादनम् अभिनन्दनं शुभेच्छाः शुभाशीर्वचनं च विनिवेदयामि। सर्वदा अस्माकं प्रियव्रतः प्रशान्तः बुद्धेश्वरः तत्र सर्वदा एव ते प्रयत्नशीलाः भवन्ति। अहं तु चिन्तयामि ते तु मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च एतत् मुनित्रयं विहाय व्यासः जीवितुं न शक्नोति, व्यासश्री परिवारः अपि जीवितुं न शक्नोति। अतः तेभ्यः मम शुभेच्छाः शुभकामनाः। अस्माकं कृते तिस्रः शक्तयः एव भवन्ति, अतः तासां शक्तीनां सहयोगं नीत्वा वयम् अग्रे सरामः। पुनरेकवारं सर्वेभ्यः अभिवादनं शुभेच्छाः शुभकामनाः शुभाकांक्षाः शुभाशीर्वचनं विनिवेद्य वनमाली विश्वाल महोदयेभ्यः विशेषरूपेण मम अभिनन्दनं स्वागतं विनिवेद्य छात्राः व्याकरणशास्त्रं प्रति अधिकाधिक भावेन आकृष्टाः भवन्तु इति उक्त्वा विरमामि विस्तरात्। धन्यवादाः, नमस्काराः। अनुगृहीताः वयम् आचार्याणाम् आशीर्वचसा प्रोत्साहन अस्मान् तेषाम् अयं स्वभावः सर्वदा ये भवन्ति तेषां पृष्ठतः भूत्वा गमयन्ति इति तेषाम् इदं वैशिष्ट्यम्। आचार्याः अत्र मार्गदर्शकत्वेन प्रतिरविवासरं सत्यपि कार्ये अत्र उपतिष्ठन्ते इति अतः तेषां चरणनलिनयोः प्रणतिततिः विनिवेद्य कालः समागतः यदर्थं वयं क्षमाणाः वर्तामहे। किञ्चित् आचार्याणां विषये सर्वैः उक्तं नाधिकम् अहं वच्मि। केवलं सव्यसाची इति पदं मम मनसि आगच्छति। सव्यसाची नाम सव्यसाची इति सव्येन वामेन सचति वाणं सचति इति सव्यसाची, अर्थात् उभयहस्तेन तस्य धनस्य वैशिष्ट्यमासीत् कृत्वा तस्य सव्यसाची इति नाम। तत्तादृशाः आचार्याः वनमाली विश्वाल महोदयाः इति वक्तुं न शक्यते। यथा पारंपरिक विद्यायाम् अमीशां गतिः तथा अर्वाचीन विद्यायामपि अमीशां गतिः, यथा व्याकरणे गतिः तथा काव्ये गतिः, यथा दर्शने गतिः तथा शोधे गतिः। तत्र अमीशाम् अस्ति। ओम्नि प्रेजेंट इति आङ्ग्लशब्दः कश्चन उपयुज्यते। तत्तादृशाः आचार्याः अद्य अस्माकं सौभाग्यात् समुपलब्धाः सन्ति इति कृत्वा नलिनयोः प्रणतिततिः विनिवेद्य तान् आचार्याम् अनुरुन्धे यत् व्याकरणशास्त्रे काः खलु शोधसम्भावनाः भवितुमर्हन्ति, येन ये अत्र संलग्नाः सन्ति ते कथंकारम् उपकृताः भूयासुः इति तत् आश्रित्य आचार्याः अस्मान् उपकुर्वन्ति। वन्दे मुनित्रय पुरस्कृतान् जे तथ्यं प्रामाण्यम् उत्तरोत्तरम् पाणिनिं सूत्रकारं च वन्दे तं परमर्षिणं पाठाभ्यां च अनुशासकम् वन्दे कात्यायनं महर्षिणं योगायुर्वेदवेत्तारम् अंजलिम् तां च परम्परां वन्दे वर्तिनीम् एवं परम्परां वन्दे पाणिन्युत्तरवर्तिनीम्। आचार्याश्च प्रसिद्धाजे तन्त्रे पाणिनीये च तान् भाष्योपभाष्यकर्तृंश्च व्याख्यातृमण्डली तरे तंत्रे
च संतितान् एकतंत्रेण वन्देऽहं प्रशासकान् तान् सर्वान् प्रायुतान् संप्रदायान्तराणां च वन्दे चाचार्य मंडलीम्। व्यासश्री परिवारेण समायोजिते अंतर्जालीयस्मिन् व्याकरण व्याख्यान सत्रे समुपस्थितानां समेषां हार्दं स्वागतम् अभिनन्दनं च। अस्य सत्रस्य सभापतयः प्रोफेसर हरेकृष्ण शतपथी महोदयाः, कुलपतिचराः तिरुपतिस्थ राष्ट्रीय संस्कृत विश्वविद्यालयस्य तथा पूर्वकुलपतयः अध्यक्षाश्च अध्यात्म विद्या अध्ययन केन्द्रस्य कीट विश्वविद्यालयस्य परमश्रोतः सत्र समन्वयकाः आचार्याः किशोरचन्द्र पाढी महोदयाः ये व्याख्यानान्ते समन्वयं कल्पयिष्यन्ति। डॉक्टर दुर्गाशरण रथ महोदयाः हि मंगलाचरणं प्रस्तुतम्। संयोजकाः डॉक्टर बुद्धेश्वर षडंगी महोदयाः ये सत्रेस्मिन् धन्यवादान् अपि अर्पयिष्यन्ति। सहसंयोजकाः डॉक्टर प्रशांत कुमार महाल महोदयाः ये इदानीं स्वागतवचांसि प्रस्तुतानि। संचालकाः समन्वयकाश्च डॉक्टर प्रियव्रत मिश्र महोदयाः जैश्चात्र योगसूत्रं स्थापितम्। अस्मिन् अंतर्जालीय कार्यक्रमे विद्वांसः, शोधछात्राः, गवेषकाः संयुक्ताः सन्ति। एकतंत्रेण व्यासश्री परिवार पक्षतः हार्दिकम् अभिनन्दनं च करोमि। या भूमिकया सह विशिष्ट व्याख्यानं च यथाकालं प्रस्तोतुमिहे। अद्यतन सत्रस्य व्याख्यान विषयः व्याकरण शास्त्रीय शोध संभावना। व्याकरण शास्त्रीय शोध संभावना इत्युक्ते भागत्रयं स्पष्टमस्ति। स्वरूपं तथा व्याकरण शास्त्रे तस्य संभावनाश्च। शोधो नाम किमिति सर्वे जानन्ति। शोधस्य प्रतिपादितम् अस्ति व्याख्याकारैः अपि स्वस्वरीत्या प्रतिपादितम्। प्राचीना भारतस्यास्ति परंपरा टीका व्याख्या समीक्षाश्च न काश्चन इति मदीयात् हस्तलेख शास्त्रात् उद्धरामि। कारेण मल्लिनाथेन नामूलं लिख्यते किंचित् नानपेक्षितम् उच्यते। तेन पूर्वं संकेतितम्। अतएव संक्षेपेण शोधस्य स्वरूपं प्रतिपादयितुं हस्तलेखशास्त्रात् काश्चन कारिका येन संस्कृत शोध विषये काचित् स्पष्टता अथवा किंचित् अनुस्मरणं भवेदिति वक्तव्यम्। एतच्च मे हस्तलेखशास्त्रं प्रकाशितायां स्वाध्याय नाम्न्यां पत्रिकायां प्रकाशितम्। योगेन शोधश्च शाब्दिकैर्मतः गोशब्दो ज्ञानवाच्योऽस्ति गोरेषणा गवेषणा। धातोः प्रयुज्यते शब्दोऽयं पद्यते स्वर्णपात्रेण सर्वदा वारणं चेष्टम्
तद अपवारणं चेष्टं क्षणपूर्वकम् जिज्ञासा प्रश्नसङ्ख्याभिः शोधः पोषणमाप्नुयात् शङ्का चोत्थाप्यते तत्र कथं कदा केनादिभिः उत्तरं समाधानं च गृह्यते शोधतन्त्रे प्रसिद्ध्यन्ति बिन्दवः पञ्चशाः पुनः उच्यते बुधैः शोधार्थिभिस्ततः कुर्यात् तथ्यसङ्कलनं सम्यक् सन्ति विधयः पञ्चशाः स्मृताः हि कश्चित् ततोवलोकनात्मकः अनुसार प्रश्नोत्तरी विधि पुनः जीवनवृत्त विधिश्च प्रायोगिको विधिस्तथा तथ्य विश्लेषणं तत्र तृतीयः पक्षः उच्यते तथ्य विश्लेषणोत्तरम् आदौ संरचना तस्याः सत्यापनं ततः परम् एवं क्षेत्रेषु सर्वेषु शोधतन्त्रम् एवं अन्याः कारिकाः तत्र सन्ति समयाभावात् तासां समये समासां कारिकाणाम् उल्लेखः तत्र शोधः अनुसन्धानं गवेषणा वा किमिति का इति भवन्तः सर्वे जानन्ति संस्कृत अपि ज्ञातव्या भवति व्याकरणशास्त्रस्य सुमहती परंपरा सा च परंपरा न केवलं प्राचीना किन्तु वैज्ञानिकी अपि वर्तते अस्यां परंपरायां पाणिनीयतन्त्रस्य महत्त्वं सर्वातिशायि संस्कृत व्याकरणशास्त्र परंपरा स्थूलरूपेण युज्यते व्याकरण परंपरा तथा व्याकरण परंपरा चेति त्रिमुनि व्याकरणस्य प्राधान्यं सर्वजन स्वीकृतं यद्विस्मृतम् अदृष्टं वा यद्विस्मृतम् अदृष्टं वा सूत्रकारेण तत्स्फुटं वाक्यकारो ब्रवीत्येव तेनादृष्टं च भाष्यकृत् अष्टाध्यायी महाभाष्ये पुस्तके ततोऽन्यत् पुस्तकं यत्तु तत्सर्वं धूर्तचेष्टितम् एतत् प्रसंगे अत्यान पतंजलि सदृशानां मुनिस्वरूपाणां त्रयाणाम् आचार्याणां संज्ञा एतेषाम् आचार्याणां सूत्रवार्तिक भाष्याणि उत्तरोत्तरं प्रामाणिकानि इति तथ्यं यथोत्तरं मुनीनां प्रामाण्यम् इत्यादि वचनैः प्रमाणितं भवति तत्रापि यथोत्तर मुनीनां प्रामाण्यम् इति तथ्यं सुविदितं व्याकरणं पाणिनेः रम्यं तत्र महाभाष्यं हृद्या तत्रापि पस्पसा तेन पाणिनि पूर्व व्याकरण परंपरायां ग्रंथेषु स्मृतानां संख्याकानाम् आचार्याणां सप्रमाणं शुचि काश्यप गार्ग्य गालव चाक्रवर्मण शाकटायन साकल्य सेनक स्फोटायनश्चेत्यादयः स्मृताः सन्ति तथा अन्ये च आचार्याः विस्मृताः उपेक्षिताश्च वर्तन्ते किन्तु पाणिनिना अनुल्लिखिताः अपि आचार्याः तत्पूर्ववर्तिनः महेश्वर बृहस्पति इंद्र वायु भारद्वाज भागुरी पुष्करसादि चारायण काशकृष्ण वयाघ्रपद्य माध्यन्दिनी रौढ़ी शौनकी गौतम व्याड़ी प्रभृतयः प्रसिद्ध्यन्ति एवमेव पाणिन्युत्तरवर्तीषु आचार्येषु कातंत्र व्याकरणकारः सर्ववर्मा
चांद्र व्याकरणकारः चंद्रगोमी, क्षपणकः, जैनेन्द्र व्याकरणकारः देवनंदी, वामनः, पाल्यकीर्ति, भोजदेवः, शिवस्वामी, भद्रेश्वर सूरी, वर्धमानः, महेंद्रः, मलयगिरी, अनुभूति स्वरूपाचार्यः, बोपदेवः, पद्मनाभश्चेत्यादीनाम् आचार्याणां नामानि सुप्रसिद्धानि। परम्परायामपि सर्वग्रन्थाः व्याख्याग्रन्थाश्च। व्याकरणम् आश्रित्य व्याख्या दृश्यते। व्याख्या परंपरा तथा प्रक्रियानुसारिणी सूत्रानुसारिण्यां व्याख्या परंपरायां काशिकादयः तथा अन्यां व्याख्या परंपरायां वैयाकरण सिद्धांत कौमुद्यादयः प्रसिद्ध्यन्ति। तथापि भट्टोजी दीक्षितस्य वैयाकरण सिद्धांत कौमुदी तद्दे अतएव उच्यते कौमुदी यदि नायाति कौमुदी यदि चायाति वृथा भाष्ये परिश्रम। सिद्धांत कौमुद्यापि 25 टीकाः समुपलभ्यन्ते। इयमपि संस्कृत व्याकरण परंपरा प्राचीन नव्य भेदेन द्विधा विभक्ता अस्ति इति भवन्तः जानन्ति। व्याकरण शास्त्र परंपरा मया व्याकरण दर्शन कारिकायाम् एवं उल्लिखिता। व्याख्याने सरसताम् आनेतुं कारिकाः मया उल्लिख्यन्ते। शास्त्रस्य परंपरा वैदिकीशा लौकिक्यस्ति क्वचिदेवो भयात्मिका। वेदांगेषु मुखं व्याकरणं स्मृतं ऋते व्याकरण ज्ञानं वेद व्याख्या न सिद्ध्यति। प्रातिशाख्यानां वैदिकत्वेन व्याकरणेषु सर्वेषु लौकिक व्याकरणं च पाणिनेः। तस्य व्याकरणस्यैव महत्त्वं परिवर्तते। प्रातिशाख्योक्त सूत्राणि च कानिचित् तद्वदेवोपलभ्यन्ते सामान्य परिवर्तने। तो अष्टाध्याय्यां प्रातिशाख्य सूत्राणि द्रष्टुं शक्यन्ते। व्याकरणं प्रायः द्विधा विभज्यते। पुनः पाणिनेः पूर्ववर्ती च तथैव उत्तरवर्ती। एवमेव पाणिनेः पूर्ववर्तिनो वैयाकरणाः के इति आचार्याः। पाणिनेः पूर्ववर्तिनः जैश्च व्याकरणं शास्त्रं पल्लवितं सुपुष्पितं सन्ति न मानवाचार्याः देवाचार्याश्च केचन। तो के आचार्याः मया उल्लिखिताः ते केचन मानवाचार्याः केचन देवाचार्याः। सन्ति न मानवाचार्याः देवाचार्याश्च केचन उल्लिखितास्ति ऋक्तन्त्रे देवाचार्य परंपरा। देवाचार्य परंपरा प्रोक्तवान् प्रथमं ब्रह्मा बृहस्पतिं स्वप्येवं प्रोक्तवान् इंद्रं मुक्तवान्। भारद्वाजस्तु चान्येभ्यो शब्दशास्त्रं प्रदत्तवान् एवं च मर्त्यलोकेऽस्मिन् शब्दशास्त्रं प्रवर्तते। दृश्यते सा परंपरा क्वचित् प्रमाणभूतापि तैत्तिरीया च संहिता। पृथक् कर्तुम् इन्द्रो निवेद्यते यदा अवक्रम्य चताम् इन्द्रो मध्यतो व्याकरोत् पुनः चाद्य नोपलभ्यते सर्वथा। ततश्च त्रीणि सूत्राणि समगृह्णत् युधिष्ठिर मीमांसकः ऐन्द्र व्याकरणात् त्रीणि सूत्राणि तत्र उल्लिखति। ऐन्द्र व्याकरणम् इदानीं नोपलभ्यते।
प्रथमं सूत्रम् उच्यते। अथ वर्णसमूहः इति एकं सूत्रम्। अर्थपदं द्वितीयम् तद् ऐन्द्रव्याकरणस्य वै अन्त्यवर्णसमुद्भूता धातवः परिकीर्तिता इति तृतीयसूत्रं च साम्प्रतम् उपलभ्यते। एतानि त्रीणि सूत्राणि तत्र शोकीय इतिहासे उल्लिखितानि। इन्द्रस्य व्यापकं च समुद्रवत् आयां देवबोध नाम टीकाकारः ब्रवीति, महाभारतस्य टीकायां ब्रवीति, जान्युज्जहार महेन्द्रात् व्यासो नवात् पदरत्नानि पाणिनिगोस्पदे प्रसिद्धा एव। डम्बरो इति वक्तुं शक्यते। एवं व्याकरणस्यास्ति माहेश्वरी परंपरा। एतेषाम् अतिरिक्ताश्च देवाचार्यास्तु केचन वायुचन्द्रजमैः रुद्रो वरुण सोम वैष्णवः व्याकरणप्रणेतारः चन्द्रोऽन्यश्चन्द्रगोमिनः। अयं चन्द्रः चन्द्रगोमिनः भिन्नः, अतः देवाचार्यः। प्रमाणं किम् आचार्याणां देवलोकनिवासिनां न चैषाम् इतिहासस्तु मानवाचार्यवत् पुनः। तो देवाचार्याणाम् इतिहासो न उपलभ्यते, तर्हि तेषां वचने किं प्रामाण्यम्? अतस्तेषाम् उल्लेखोऽपि नैव पाणिनिना कृतः, तेन किन्तु दशाचार्याः स्वाष्टाध्याय्यां च संस्कृताः। अतएव पाणिनिना तेषां देवाचार्याणाम् उल्लेखः प्रमाणाभावात् इतिहासस्य अभावात् न कृतः इति केचन मन्वते। तच्च तथ्यं मया एतासु कारिकासु प्रतिपादितम्। वस्तुतः आसु कारिकासु मया नैकाः शोधसम्भावनाः सङ्केतिताः। अस्तु, प्रकृतम् अनुसरामः। व्याकरणशास्त्रे शोधस्य सम्भावनास्तु सर्वेषु शास्त्रेषु परिवर्तन्ते। व्याकरणशास्त्रं न तत्र अपवादः। किन्तु व्याकरणशास्त्रे कीदृश्यः शोधस्य सम्भावनाः भवन्ति इति संक्षेप्य किञ्चित् विचारयामः। यतोहि व्याकरणशास्त्रे शोधस्य अनन्तसम्भावनाः। तासामत्र एकस्मिन् व्याख्याने प्रतिपादनं दुस्सहमेव। किन्तु स्थालिपुलाकन्यायेन केषाञ्चिदेव पक्षाणाम् अत्र प्रकाशनं करिष्यते। तेषां सर्वेषां पक्षाणाम् एकेन दृष्टान्तेन प्रतिपादनं करिष्यते। संस्कृत व्याकरणशास्त्राध्ययनस्य अद्यतनसन्दर्भे प्रासंगिकता वर्तते। अयमेको व्यापकः विषयः। अत्र सम्बद्धाः नैके उपविषयाः भवितुम् अर्हन्ति। भाषासाहित्यसन्दर्भे व्याकरणशास्त्रस्य प्रासंगिकता, सामाजिकसन्दर्भे प्रासंगिकता, सांस्कृतिकसन्दर्भे प्रासंगिकता, विविध वैज्ञानिकसन्दर्भे प्रासंगिकता आदि। किन्तु आदौ किञ्चित् व्याकरणशास्त्राध्ययनस्य प्रयोजनं बिम्बसामहे। व्याकरणाध्ययनस्य अथवा व्याकरणशास्त्राध्ययनस्य प्रयोजनं प्राचीनकालेऽपि आसीत्, अद्यतनकाले वर्तते, भविष्यत्कालेऽपि वर्तिष्यते। एतदपि विचारणीयमस्ति। शास्त्रसम्मतानां व्याकरणाध्ययनप्रयोजनानाम् अद्यतनसन्दर्भे प्रासंगिकता वर्तते। वस्तुतः प्राचीनशास्त्रोक्तव्याकरणाध्ययनप्रयोजनान्येव अद्यतनसन्दर्भे आधारीभूतानि सन्ति। स्थानकाल आवश्यकतादि भेदेन केवलं तत्र स्वरूपभेदः भवितुम् अर्हति। अतः तेषां प्रयोजनानाम् अद्यतनसन्दर्भे कीदृशी प्रासंगिकता वर्तते इत्यत्रापि शोधस्य सम्भावना वर्तते एव।
पतंजलिना व्याकरणाध्ययन प्रयोजनानि द्विधा प्रोक्तानि मुख्यानि रक्षोहागम लघ्व संदेह प्रयोजनम् एवमेव गौणानि तेषुराः दृष्टः शब्दः यदधीतं यस्तु प्रयुज्यते इत्यादि अविद्वांसः तत्र रसम्यां पुत्रस्य इत्यादि तत्र समयाभावात् सर्वेषाम् उल्लेखः नैव क्रियते। एवमेव भर्तृहरिः वाक्यपदीये प्रतिपादयति इदमाद्यं पदस्थानं सिद्धिसोपानपर्वणाम् इयं सा मोक्ष्यमाणानाम् अजिह्वा राजपद्धति तत्र व्याकरणाध्ययनस्य प्रयोजनं निर्दिशति। तद्वारम् अपवर्गस्य वाङ्मलानां चिकित्सितं पवित्रं सर्वविद्यानाम् अधिविद्यं प्रकाशति। नामार्थिकाम् इमां कश्चित् व्यवस्थां कर्तुमर्हति तस्मात् निबध्यते शिष्टैः साधुत्व विषया स्मृतिः। येषु लोकोत्तर प्रयोजनानि सन्ति लौकिक प्रयोजनानि अपि सन्ति। उभयत्र शोधस्य संभावना वर्तते। अद्यतन संदर्भे व्याकरण अध्ययनस्य लोकोत्तर प्रयोजनानि कानि भवन्ति लौकिक प्रयोजनानि च कानि सम्भवन्ति इति किञ्चित् विचारणीयम्। यानि प्राचीनानि प्रयोजनानि सन्ति तानि तु सन्त्येव तत्र नास्ति काचन विप्रतिपत्तिः। तत्र च लोकोत्तर प्रयोजनानि यथा अखिलं शास्त्रं तदङ्गतया व्याकरणशास्त्रमपि पुरुषार्थचतुष्टय साधकत्वात् मोक्षदम् अस्ति। एतत् लोकोत्तर प्रयोजनम्। व्याकरणशास्त्रं तु दर्शनत्वेन स्वीकृतमस्ति शास्त्रकारैः। शब्दस्य ब्रह्मत्वं प्रतिपाद्य नैके व्याकरणसिद्धान्ताः व्याकरणप्रसङ्गेऽपि संयोजिताः। व्याकरणस्य मोक्षदस्वरूपप्रतिपादकानि वचनानि यथा महाभाष्ये वाक्यपदीये तथा अन्यत्र च वर्तन्ते। एवमेव व्याकरणाध्ययनस्य लौकिक प्रयोजनानि बहूनि तत्र परिगणितानि। एतानि प्रायः भाषाशिक्षणप्रसङ्गे प्रासङ्गिकानि अपि भवन्ति। तदाधारेण भाषाप्रयोजनानां सामान्यरूपेण एते बिन्दवः भवितुमर्हन्ति। स्वरदोषपरिहारः, उच्चारणदोषपरिहारः, अपशब्दप्रयोगदोषपरिहारः अर्थात् साधुशब्दप्रयोगोपायः, लघुनोपायेन साधुशब्दप्रयोगज्ञानम्, साध्वसाधुशब्दप्रयोगे सन्देहनिवृत्तिः, अभीष्टार्थबोधे सन्देहनिवृत्तिः, एकस्य शब्दस्य भिन्नार्थकत्वज्ञानम्, विभिन्नशब्दानाम् अनेकार्थप्रतिपादकत्वज्ञानम्, नामाख्यातोपसर्गनिपातरूपाणां चतुर्णां पदानां स्वरूपज्ञानम् तथा प्रकृतिप्रत्ययविभागज्ञानम् च। यद्यपि स्वरगतदोषाः मुख्यतया वैदिकमन्त्रेषु अनर्थम् उत्पादयन्ति तथापि लौकिकप्रयोगे समासादिनिर्धारणप्रसङ्गे स्वराणां ज्ञानम् आवश्यकमेव। किन्तु मया अद्यतनसन्दर्भे अपि किञ्चित् विचारितम्। तद् भवतां समक्षम् उपस्थापयितुम् इच्छामि। तद्यथा भाषाशिक्षणदृष्ट्या व्याकरणाध्ययनस्य प्रयोजनानि च एवं भवितुम् अर्हन्ति। यथा संस्कृतभाषायाः अस्तित्वरक्षणम्। व्याकरणज्ञानं विना संस्कृतभाषायाः स्थितिः शोचनीया भविष्यति। अपशब्दप्रयोगैः सा भाषा प्राकृतभाषा एव सम्पत्स्यते। एवमेव वैदिकलौकिकवाङ्मयानां संरक्षणम् एतदपि व्याकरणाध्ययनस्य प्रयोजनम्। वेदाः, ब्राह्मणाः, आरण्यकानि, उपनिषदः, पुराणानि, रामायणं, महाभारतं, भास, कालिदास, माघ, भारवी, श्रीहर्ष, भवभूति, बाणभट्ट, सुबन्धु, दण्डी इत्यादीनां काव्यानि, दर्शनादि शास्त्राणि संस्कृतभाषया एव निबद्धानि सन्ति। व्याकरणाध्ययनं विना एतानि वैदिकलौकिकवाङ्मयानि
पठितुम् अवबोद्धुं च न शक्यन्ते। एवमेव नूतनकाव्यलेखनम् अत्रापि व्याकरणाध्ययनस्य प्रयोजनं सिद्ध्यति। संस्कृते बहूनि काव्यानि दृश्यश्रव्याणि विरचितानि आसन्। इदानीमपि उत्तमोत्तमानि काव्यानि लिख्यन्ते। छन्दोबद्धरचनार्थं संधि समासादीनां ज्ञानम् आवश्यकम्। व्याकरण ज्ञानं विना शोधं च कर्तुं शक्यते। अतएव अत्र शोधस्य संभावना वर्तते इति मया अत्र अद्यतन संदर्भे व्याकरणस्य क्या आवश्यकता इति अत्र विमर्ष्टुम् इच्छामि। संस्कृतभाषायाः मर्यादारक्षणम्। संस्कृतभाषायाः काश्चन मर्यादाः भवन्ति। मर्यादानाम् अनुपालने एव संस्कृतस्य अस्तित्वम् अक्षुण्णं स्थास्यति। तासाम् उल्लङ्घने च महान् अनर्थः आपतिष्यति। उदाहरणार्थं कश्चन नियमो वर्तते, संहितैकपदे नित्या धातुपसर्गयोः नित्या समासे वाक्ये तु सा विवक्षाम् अपेक्षते। अर्थात वाक्ये संहितां संधिं क्रियतां न वा क्रियतां, किन्तु एकपदे धातुपसर्गयोः मेलने तथा समासे च संधिः अवश्यं करणीया। तेनैव संस्कृतस्य मर्यादा रक्षिता भवति। व्याकरण ज्ञानं विना एतस्याः मर्यादायाः अभिरक्षणं न सम्भवति। व्याकरण शब्दानां व्युत्पत्ति ज्ञानम् एतदपि व्याकरण अध्ययनस्य प्रयोजनम् अद्यतन संदर्भे। शब्दानाम् अर्थज्ञाने व्युत्पत्ति ज्ञानस्य महती आवश्यकता भवति। यः प्रकृति प्रत्यय विभागं जानाति सः शब्दान् व्युत्पादयितुं शक्नोति। यास्केन निरुक्ते बहूनां शब्दानां निरुक्तिः कृता। व्याकरण ज्ञानमेव एतासां व्युत्पत्तीनाम् आधारः। अस्माकं व्याकरण पद्धतयः यास्कस्य निरुक्तेनापि प्रभाविताः दृश्यन्ते। सत्यमेव प्रतिपादितं केनापि काणादं पाणिनीयं च सर्वशास्त्रोपकारकम्। वस्तुतः व्याकरणशास्त्रे तु तत्कालिकं संपूर्णं भारतवर्षं चित्रितं दृश्यते। देवशरण अग्रवालेन इंडिया एज नोन टू पाणिनि पुस्तकेस्मिन् अष्टाध्याय्याम् उपलब्ध सांस्कृतिक सामग्रेः अध्ययनम् अक्रियत। तस्यैव आचार्यस्य पाणिनिकालीनं भारतवर्षमपि प्रसिद्ध्यति। एवमेव आचार्य प्रभुदयाल अग्निहोत्रिणः पतंजलिकालीनं भारतं राष्ट्रभाषा परिषद पटनातः प्रकाशितं। एतादृशेषु शोधपुस्तकेषु व्याकरणशास्त्रीय शोधसंभावनाः पदे पदे संकेतिताः सन्ति। एवमेव व्याकरणशास्त्रे नीतिशास्त्रप्रकरणानि वचनानि अपि सन्ति। तथा महाभाष्ये अब्राह्मणोऽयं यस्तिष्ठन् मुत्रयति, अब्राह्मणोऽयं जो गच्छन् भक्षयति, तैलं न विक्रेतव्यं, घृतं न विक्रेतव्यम्, आत्मंबरीश्चरति यथमेवसेवमानः। अस्य अर्थः भवति कुक्षिं मरिणः चाटुकाराश्च हीनाः भवन्ति। एवमेव महाभाष्ये शकुनशास्त्र संबद्धानि वचनानि, न केवलं महाभाष्ये अन्यत्र व्याकरणेऽपि। यथा वाताय कपिला विद्युत् आतपायात् तिलोहिनी, वाताय कपिला विद्युत् आतपायात् तिलोहिनी, तिलकालकः पतिग्नि पाणिलेखा। वस्तुतः अष्टाध्याय्यां महाभाष्ये तथा अन्य व्याकरण ग्रंथेषु तत्कालिकस्य संपूर्ण भारतस्य भूगोलः चित्रितः वर्तते। तत्रापि महत्यः संभावनाः वर्तन्ते शोधस्य। पर्वत वन नदी जनपद नगर ग्रामाणां विवरणं, समाज संगठनं, वर्ण जाति विवरणं
तथा विविध संस्कार आश्रमादीनां वर्णनम, ग्रामवासी नगरवासीनां चित्रणम, नारीणां स्थिति, गृह सामग्री, वेशभूषा, भोजन पान परिवहन, मनोरंजनादि संस्कृति चित्रणम, कृषि वनस्पति पशुपक्षी शिल्प वाणिज्य धन मुद्रा श्रम श्रमिकाणां चित्रणम, साहित्य कला प्रसंगे शिक्षा स्वास्थ्य संगीत नृत्य नाटकादिभिः शिक्षा वेद आयुर्वेद ज्योतिर्विज्ञान स्वरूपं च चित्रितं वर्तते। तो सर्वाणि शास्त्राणि तत्र वर्तन्ते, सर्वाः संस्कृतयः तत्र वर्तन्ते, तासां तासां संस्कृतीनां तेषां तेषां शास्त्राणां च अध्ययनं कर्तुं शक्यते। अत्रापि शोधसंभावनाः महत्यः सन्ति। एवमेव देवयज्ञ मूर्ति पूजा भक्ति दर्शन व्रतोपवास धर्म धार्मिक क्रियाणां च वर्णनं विविध प्रसंगेषु उपलभ्यते। केवलं महाभाष्ये यदि महाभाष्यं यदि अनुशीलयामः तर्हि तत्र पतञ्जलिना शताधिकाः परिभाषाः तथा 300 लौकिकन्यायाः दृष्टान्ताः प्रयुक्ताः। एवमेव नैकानि उपमानानि तथा सुभाषितानि वाक्यान्यपि प्रयुक्तानि। एते च विषयाः व्याकरणशास्त्रीय शोधसंभावनां सूचयन्ति। इदानीं व्याकरणाध्ययनस्य अद्यतन सन्दर्भे वैज्ञानिकदृष्ट्या कानि प्रयोजनानि भवन्ति इति किञ्चित् परिशीलयामः। प्रसङ्गास्तु शताधिकाः भवन्ति। मया किन्तु केवलम् अत्र एक एव दृष्टान्तः भौतिकविज्ञानप्रसङ्गे प्रस्तूयते। व्याकरणे विज्ञानमिति विषयः व्याकरणशास्त्रीय शोधसंभावनायाम् अन्तर्भवितुम् अर्हति। व्याकरणशास्त्रे शोधस्य अनन्तसंभावनाः भवन्ति। मया एकस्मै शोधछात्राय शोधविषयः प्रदत्तः पातञ्जलमहाभाष्ये वर्णितानां वैज्ञानिकतत्त्वानां समीक्षात्मकम् अध्ययनम्। अस्मिन् शोधप्रबन्धे महाभाष्ये वैज्ञानिकतत्त्वानि इति विषयमधिकृत्य साङ्गोपाङ्गं सामग्रिकी चर्चा विधीयते। तत्र च तत्तद् आधुनिकविज्ञानानामपि तुलनात्मकम् अध्ययनं यथाप्रसङ्गं विधीयते। तस्य शोधकार्यम् इदानीं समाप्तप्रायं। तत्र बहूनि उदाहरणानि सन्ति। मयापि पूर्वम् एकः शोधलेखः प्रस्तुतः महाभाष्यस्य लौकिकोपयोगित्वम्। स च लेखः शाब्दित्रिपिटकायां प्रकाशितः। तत्र मया प्रतिपादितं महाभाष्ये प्राणिविज्ञानसम्बद्धानि वचनानि सन्ति यथा मातृकं गावो अनुहरन्ते, पैतृकम् अश्वा अनुहरन्ते, कपोतः शरदं पस्पशाते, अर्थात कपोतः शरद ऋतौ मैथुनं काङ्क्षते, श्वानः खल्वपि मुमुर्षवः एकान्तशीलाः सुनाख्याश्च भवन्ति। तो मरणासन्नः श्वानः एकान्तशीलाः सुनाख्याश्च भवन्ति। गोमयात् वृश्चिको जायते, गोलोम बिलुमयोर्दुर्वा जायन्ते इत्यादि। तत्र गुरुत्वाकर्षणसिद्धान्तेन पतञ्जलेः कः सम्बन्धः इति किञ्चित् चर्चितुम् इच्छामि। कदाचित् सम्भाषणसन्देशे एकः लघुलेखः प्रकाशितः आसीत्। गुरुत्वाकर्षणसिद्धान्तः न्यूटनेन ऐदं प्राथम्येन प्रतिपादितः इति लोके श्रूयते सर्वत्र। इंग्लैंड देशीयः न्यूटन महाशयः 1687 तमे वर्षे स्वरचिते प्रिंसिपियो मैथमेटिका इत्यस्मिन् ग्रन्थे गुरुत्वाकर्षण सिद्धान्तम् ऐदं प्राथम्येन प्रतिपादयामास इति साम्प्रतिके प्रबुद्ध समाजे प्रसिद्धिः। तस्य लक्षणं किम् आसीत्, किं तेन कृतं तत् अस्ति आङ्ग्लभाषायां। किन्तु ततः 3000 वर्षेभ्यः पूर्वमेव भाष्यकारः तत् सिद्धान्तसम्बद्धं तत्त्वम् उदाहरणावसरे निरूपयति इति विरला एव जानन्ति। यद्यपि आश्चर्यं किन्तु तथ्यमिदं वर्तते यद् महाभाष्यकारस्य पतञ्जलेः समये स च सिद्धान्तः सामान्यैः अपि सुविदितम् आसीत्।
युधिष्ठिर मीमांसक सदृश इतिहासकारः पतञ्जलेः कालं 1200 विक्रमपूर्वात् पूर्वमेव निर्धारयति। एवञ्च न्यूटन महाशयात् 300 वर्षेभ्यः पूर्वमेव पतञ्जलिः गुरुत्वाकर्षण सिद्धान्तस्य चर्चाम् अकरोत्। भाष्ये गुरुत्वाकर्षण सिद्धान्त इति नाम्नः प्रयोगाभावात् स सिद्धान्तो नात्र वर्णितः इति तु वक्तव्यम् इति न वक्तव्यम्। नाम विशेषस्य प्रयोगाभावेपि गुरुत्वाकर्षण सिद्धान्तस्य यः प्रकारः साम्प्रतिकैः वैज्ञानिकैः भाष्यकारेण अस्य सूत्रस्य प्रत्याख्यानं कृतम्। तत्र अचेतनानां दृष्टान्ते भाष्यकारः गुरुत्वाकर्षण सिद्धान्तं प्रतिपादितवान्। यथा अचेतनेष्वपि तद्यथा लोष्टः क्षिप्तो वायुवेगं गत्वा नैव तिर्यग्गच्छति नोर्ध्वम् आरोहति पृथिवी विकारः पृथिवीमेव गच्छन्ति अन्तर्यतः। अयमेव गुरुत्वाकर्षण सिद्धान्तः पतञ्जलिना प्रतिपादितः। एवं नैकाः सम्भावनाः सन्ति। मया संक्षिप्य एव किञ्चित् वक्तव्यम् इदानीं समयदृष्ट्या। संस्कृत व्याकरण परम्परायाम् आधुनिक विदुषां योगदानम् इति कश्चन व्यापकः एव विषयः। तत्रापि व्याकरणशास्त्रस्य नैके शोध सम्भावनाः अन्तर्भवन्ति। प्राचीनव्याकरणं भवतु, नव्यव्याकरणं वा भवतु, व्याकरणशास्त्र इतिहासो भवतु, व्याकरणकोशो भवतु। एकं च तथ्यम् अत्र सर्वथा स्मरणीयमस्ति यदा आधुनिक विदुषां योगदानं विना संस्कृत व्याकरण परंपरा अपूर्णा तिष्ठति। किमर्थमहं वच्मि, वस्तुतः प्राचीन वैयाकरणानां कृतित्वं व्यक्तित्वम् अधिकृत्य बहूनि कार्याणि जातानि, परन्तु आधुनिक विदुषां कृतित्व व्यक्तित्व सम्बद्धानि कार्याणि इदानीं बहूनि न जातानि। तत्र आधुनिक विदुषां द्विधा विभागः कल्पयितुं शक्यते। प्राच्य विद्वांसः, तत्र भारतीय विद्वांसः, पुनश्च पाश्चात्य विद्वांसः, वैदेशिकाश्च विद्वांसः। एकतो यत्र प्राच्य विद्वत्सु नैके तत्र आधुनिकाः आचार्याः मया उल्लिखिताः सन्ति, परन्तु समयाभावात् तेषां नामानि अत्र न स्वीक्रियन्ते। एवमेव पाश्चात्य विदुषामपि जॉर्ज कडोनापल्, किपास्की इत्यादीनां बहूनां नामानि अत्र मया उल्लिखितानि, किन्तु समयाभावात् तेषां उल्लेखः मया न क्रियते। संस्कृत व्याकरण परम्परायाम् एतेषां प्राच्यानां पाश्चात्यानां च आधुनिक विदुषां महत् योगदानं वर्तते। प्राचीन व्याकरण नव्य व्याकरणयोः, प्राचीन व्याकरण नव्य व्याकरणम् इति द्विधा विभागः, तयोः तेषां च योगदानं मौलिक ग्रंथ, विविध भाषीय व्याख्या ग्रंथ, समीक्षा ग्रंथ, इतिहास कोशादि क्षेत्रेषु विभक्तुं शक्यते। तत्र विवरणमपि मया किञ्चित् संगृहीतं, परन्तु समयाभावात् तत्र तेषाम् उल्लेखः नैव क्रियते। एतदेव केवलं वक्तव्यमस्ति यत् संस्कृत व्याकरण परम्परायाम् आधुनिक विदुषां कियत् योगदानं वर्तते इति इत्यत्र शोधस्य महत्यः सम्भावनाः वर्तन्ते। तत्र एकस्मिन् अन्यस्मिन् व्याख्याने कदाचित् एतेषां विदुषां किं किं कार्यजातं वर्तते इति वक्तुं शक्यते। इदानीं तस्य परिहारः एव कर्तव्यः समयाभावात्। अपरं च पक्षं भवति व्याकरणशोधस्य। व्याकरणे भाषाशब्दस्य प्रयोगानुशीलनम्, अत्रापि शोधसम्भावना वर्तते। तत्र संस्कृतभाषायाः स्वरूपं कीदृशम् आसीत् व्याकरणे, केवलं भाषाशब्दं यदि गृह्णीमः तदानीं प्रायः संस्कृतस्य कृते भाषाशब्दस्य प्रयोगः दृश्यते। पाणिनेः अष्टाध्याय्यां सप्तसु सूत्रेषु संस्कृतस्य कृते भाषाशब्दस्य प्रयोगः द्रष्टुं शक्यते। अष्टाध्यायी केवलं भाषायाः विवेचनं नैव प्रस्तुति, अपि तु संस्कृतस्य विवेचनं प्रस्तुति।
व्याकरणं विना भाषा व्यवस्थिता नियंत्रिता च न भवति। अतोऽत्र भाषा व्याकरणयोः सम्बन्धः अपि ज्ञातव्यः। अस्तु, समयः गच्छति, अतएव अन्ये ये प्रसंगाः सन्ति केवलं संक्षिप्य तत्र चर्चा विधास्यते। तत्र संगणकं संस्कृतम् इति अद्य कश्चन प्रसंगः सर्वत्र चर्चायां दृश्यते। अयमपि विषयः व्याकरणशास्त्रीय शोधसम्भावनायाम् अन्तर्भवति। अद्यतनकालात् 2600 वर्षेभ्यः पूर्वं पाणिनिना एवं कश्चित् चमत्कारः कृतः यदद्य पाणिनिः सूपर् कम्प्यूटर् इति उपाधेः विना विभुष्यति। तत्र पाणिनि विषये भवन्तः सर्वे जानन्ति। अष्टाध्यायीं प्रायः 3965 सूत्रमाध्यमेन संस्कृतभाषायै एतादृशी वैज्ञानिकता प्रदत्ता पाणिनिना यदद्य अष्टाध्यायी संगणक विज्ञान संरचनया बहु साम्यं स्थापयति इति विद्वद्भिः प्रतिपाद्यते। अद्य पाणिनेः इदं व्याकरणं कंप्यूटर प्रोग्रामिंग इत्यस्य कृते नेचुरल लैंग्वेज प्राकृतिकी भाषा सिद्ध्यति। अष्टाध्याय्याः एतानि सूत्राणि यथावत् अथवा पुनर्गठितानि कृत्वा एतत् लक्ष्यं प्राप्तुं शक्यते इति इदानीं शोधकर्तारः वदन्ति। अस्तु, अस्मिन् विषये अपि बहु वक्तुं शक्यते, परन्तु यथा मया उक्तं समयाभावस्तु वर्तते एव। तर्हि एवमेव पाणिनेः व्याकरणस्य वैज्ञानिकता अपि बहुधा शोधद्वारम् उन्मोचयति। शोधसम्भावनाश्च अत्र दृश्यन्ते। इदानीं पाणिनेः व्याकरणस्य वैज्ञानिकता विषये भवन्तः सर्वे जानन्ति। तत्र एतादृशी वैज्ञानिकता वर्तते यत् पाणिनिः सूचना प्रौद्योगिक्याः आदिपुरुषः मन्यते। तेन तदानीन्तन व्यावहारिक संस्कृत भाषाया विश्लेषणाय भाषाशास्त्रस्य नैकानि मूलतत्त्वानि आविष्कृतानि, यानि अन्य भाषा विश्लेषणेऽपि शक्य समन्वयानि सन्ति। अतः आधुनिक भाषा वैज्ञानिकैः विशेषतः नोम चॉम्स्की प्रभृतिभिः स्वसिद्धान्तानां स्पष्टीकरणार्थं पाणिनेः उपयोगः कृतः। सम्प्रति संस्कृत संगणक भाषा विज्ञानं कंप्यूटेशनल लिंग्विस्टिक्स इन संस्कृत इति भाषाशास्त्रस्य नवीनः अवतारः। अयमपि विषयः व्याकरणशास्त्रीय विषयः एव। तत्र व्याकरणशास्त्रस्य शोधसम्भावना अत्रापि वर्तते। संक्षिप्य एव किञ्चित् वक्तव्यम् इति अग्रे एव गच्छामि। अत्र व्याकरणे पारिभाषिक पदावली इति विषयम् अधिकृत्य शोधः कर्तुं शक्यते। स्वतंत्र संकेतेन व्यवहारे संदिग्धार्थानाम् अर्थविशेषे नियमनाय शास्त्र परिकल्पित नियतार्थ संपादनाय च पारिभाषिक पदावली अपेक्षते। अन्य शास्त्रेभ्यः पाणिनिना प्रसिद्धार्थक संज्ञाः उदाह्रियन्ते, यथा मंत्रः, यजुः, नपुंसकं, लिंगं, क्रिया इत्यादि। तत्र पारिभाषिक पदावली विषये अपि नैकाः शोधसम्भावनाः सन्ति। तत्र समयः नास्ति सर्वं चर्चितुम् अत्र। यतो अहं जानामि भवन्तः सर्वे इदानीं क्लान्ताः स्युः। तत्र वैज्ञानिकतायां लघुतायां च अन्येपि सिद्धान्ताः प्रसिद्ध्यन्ते, यथा उच्छर्ग अपवाद सिद्धान्तः, अनुवृत्ति प्रवृत्ति निवृत्ति सिद्धान्तः, अनुबंध सिद्धान्तः इत्यादि। तत्र विभाषा सिद्धान्तः अपि अष्टाध्याय्यां महत्वपूर्णम्। विकल्पार्थं पाणिनिना त्रयाणां शब्दानां प्रयोगः कृतः। वा विभाषा अन्यत्र च। अष्टाध्याय्यां वा शब्दस्य प्रयोगः 106 वारं, विभाषा इत्यस्य प्रयोगः 93 वारं, तथा अन्यतरस्यां
अस्य शब्दस्य 112 बारं प्रयोगः जातः। परन्तु एते त्रयः शब्दाः पर्यायभूताः न सन्ति। पाणिनि एज ए वेरिएशनिस्ट इत्यस्मिन् पुस्तके पॉल कृपार्सी महोदयेन एषां शब्दानां प्रयोगः दर्शितः। बा मीन्स और रादर प्रिफरेबली, विभाषा मीन्स और रादर नॉट, प्रिफरेबली नॉट, अन्यतरेषाम् इत्युक्ते आइदर वे अल्टरनेटिवली। किन्तु प्रायशः किन्तु तत्र स्वारस्यमपि वर्तते प्रत्येक शब्दस्य। सिद्ध सिद्धान्तः अष्टाध्याय्यां सिद्धा सिद्धभेदेन खण्डद्वयं विद्यते। सपाद सप्ताध्यायं प्रति त्रिपाद्य सिद्धा, त्रिपाद्यमपि पूर्वशास्त्रं प्रति परशास्त्रम् असिद्धम्। अत्रापि महतः शोधस्य सम्भावना वर्तते। एवमेव केवलम् अन्तिमं बिन्दुं किमपि संस्पृश्य विरमामि। अत्र हस्तलेखसम्बद्धाः शोधाः अपि शोधस्य सम्भावना अपि व्याकरणशास्त्रे वर्तते। सर्वेषां शास्त्राणां कृते तत्र अवसरः वर्तते एव। अत्र यथा भवन्तः जानन्ति, एतच्च समग्रं व्याकरणतन्त्रम् इदानीं द्विधा उपलभ्यते, प्रकाशितपुस्तकरूपेण तथा हस्तलेखपुस्तकरूपेण। अत्र किन्तु अस्मिन् बिन्दौ अस्माभिः हस्तलिखित व्याकरणपुस्तकानामेव चर्चा किञ्चित् संक्षेप्य एव विधास्यते। यस्मिन् कस्मिन् हस्तलेखसङ्ग्रहालये सङ्गृहीतानां हस्तलेखानां विषये ज्ञातुं तत्र प्रकाशिताः हस्तलेखविवरणात्मिका सूची, तत्र डेस्क्रिप्टिव् कैटलॉग यद्भवति तद् द्रष्टव्यं भवति। केवलं गङ्गानाथ झा परिसर वर्तते प्रयागे, तत्र अहम् आसम्। तदाधारेण किञ्चित् तथ्यम् इदानीं निमेषद्वयेन प्रस्तुय विरमामि। तत्रत्या विवरणात्मिका हस्तलेखग्रन्थसूची 13 भागेषु प्रकाशिता वर्तते। तत्र च 6 खण्ड व्याकरण शिक्षा निरुक्तकोशखण्ड, यत्र 4223 ग्रन्थानां हस्तलेखग्रन्थानां चर्चा वर्तते। तत्र व्याकरणविषयकाः हस्तलेखाः तत्र 3378, शिक्षाविषयकाः हस्तलेखाः 83, निरुक्तविषयकाः हस्तलेखाः 101, कोशविषयकाः हस्तलेखाः 658। एवं शिक्षा निरुक्त कोशांश्च आहृत्य अत्र 6 खण्डे पूर्वमया यदुक्तं 4223 इति हस्तलेखाः सन्ति। एतेषु हस्तलेखेषु महान्तः हस्तलेखाः, बहवः हस्तलेखाः इदानीम् अप्रकाशिताः अपि वर्तन्ते। प्रकाशितानां ग्रन्थानां चर्चा अस्माभिः न क्रियते। तत्र तेषु न केवलं गङ्गानाथ परिसरे, तेषु हस्तलेखसङ्ग्रहालयेषु गत्वा तत्र तेषां हस्तलेखानाम् अन्वेषणं कृत्वा तत्र अप्रकाशितहस्तलेखानां चयनं कृत्वा तदुपरि शोधकार्यं कर्तुं शक्यते। मया तु अत्र सर्वेषु ग्रन्थेषु के हस्तलेखानां संख्या कीदृशी वर्तते इति कश्चन सङ्ग्रहः मया कृतः आसीत्। धातुपाठे केचन हस्तलेखाः सन्ति, अत्र धातुपाठटीकायां केचन सन्ति, एवम् अत्र वर्तते। परन्तु एतेषां केवलं संख्यापरिगणनेन न कश्चन लाभो भवति, अत एव तद् न उच्यते इदानीं। किन्तु अत्रापि शोधस्य महत्यः सम्भावनाः सन्ति इति किञ्चित् प्रस्तुय भवताम् अधिकं कालं न नीत्वा अत्रैव विरमामि। भवन्तः मां श्रुतवन्तः, अतः सर्वेभ्यः भवद्भ्यः कार्तज्ञं विनिवेद्य विरमामि। धन्यवादः। महानयं हर्षप्रकर्षस्यावसरः आचार्याणां सूक्ष्मेक्षिकया वयमत्र अनुगृहीताः। व्याकरणशास्त्रे शोधं कर्तुं शक्यते
इति नैके पक्षाः आचार्यैः उद्धृताः। सामाजिकपक्षो भवतु वैज्ञानिकपक्षः भवतु, यथा आचार्यैः उक्तं न्यूटन् सिद्धान्तः स्थानान्तरतमसूत्रे भाष्ये तः बाहुवेगं गत्वा बाहुवेगं क्षिप्त्वा न ऊर्ध्वं गच्छति न तिर्यक् गच्छति, पृथिवीविकारं पृथिवीमेव अधिगच्छति इति एतादृशानि उदाहरणानि महाभाष्ये वृषं परिलक्ष्यन्ते। उपरि अपि अत्र शोधं कर्तुं शक्यते, पदानां विषयेपि शोधकार्यं कर्तुं शक्यते इति नैके पक्षाः आचार्यैः उद्धृताः विषयः। अल्पीयसा कालेन समग्रमपि विषयम् उपस्थापयितुं कथंकारमपि सागरस्य गागर् इति एव भवति। अतः आचार्यैः वृषम् उपकृताः। अतः अनौपचारिकरूपेण प्रसङ्गेऽस्मिन् तेभ्यः कार्तज्ञवचांसि निवेदयामि। सम्प्रति अस्य समीक्षकत्वेन न केवलम् अस्य सत्रस्य सम्पूर्णस्य व्याकरणसत्रस्य या व्याख्यानमाला प्रचलति, सम्पूर्णस्य कृत्स्नस्य व्याकरणसत्रस्य आचार्याः समीक्षकाः अस्मत् गुरुकल्पाः किशोरचन्द्रपाढिवर्याः प्रतिरविवासरम् उपस्थाय अस्मान् समीक्षणदृष्ट्या कृतार्थयन्ति इति तान् आचार्यान् पाढिवर्यान् अनुरुन्धे यद् विषयेऽस्मिन् उक्त्वा अस्मान् अनुगृह्णन्तु। आचार्याः पाढिवर्याः वाक्यद्वयं सम्यक्तया एव वदतु। न तद् इत्युक्ते उपलक्षणतया उक्तम्, उपलक्षणेन उक्तं मया अत्र आचार्यः। सार म्यूट अछि बोधे, सार म्यूट अछि, म्यूट अस्ति, आचार्यः म्यूट अस्ति। मूकं करोति वाचालं पंगं लंघयते गिरिं यत्कृपा तमहं वन्दे परमानन्दमाधवम्। परम सम्माननीयाः अस्य कार्यक्रमस्य अध्यक्षाः प्रोफेसर हरे कृष्ण शतपथी महोदयाः, अस्य कार्यक्रमस्य आधारपुरुषाः रघुनाथ कीर्ति परिसरस्य व्याकरण मुख्य विभागस्य मुख्याः मम सुहृदाः प्रोफेसर बनमाली विश्वाल महोदयाः, प्रोफेसर बुद्धेश्वर षडंगी महोदयाः, प्रोफेसर प्रशांत कुमार मोहला महोदयाः, डॉक्टर प्रियव्रत मिश्र महोदयाः, उपस्थिताः विद्वत्तल्लजाः विद्वांसः विदुषश्च। अद्य एकः नूतनः विषयः आसीत्। शोध विषयम् अधिकृत्य अयं विषयः निर्धारितः। मन्ये व्याकरण व्याख्यानमालायाः अन्तिम विषयः अयं। प्रोफेसर बनमाली विश्वाल महोदयेन सम्यक्तया आलोचितं व्याकरण शास्त्रे शोध संभावनाः इति विषयम् आश्रित्य बहूनि उदाहरणानि प्रदत्तवन्तः। एवञ्च पाणिनेः आरभ्य अद्य पर्यन्तं सर्वेषां वैयाकरणानां मतं नीत्वा कथं शोधकार्यं करणीयम् इति तेन सम्यक् प्रतिपादितं। भवन्तः जानन्ति यत् प्रगतेः गोपनीयं तथ्यं भवति गवेषणा, सत्यस्य प्रतिष्ठा भवति गवेषणायाः लक्ष्यं। प्रतिष्ठा नाम आविष्कारः वा पुनः पुनः आविष्करणं। मौलिक उपादानस्य लिखित प्रमाणस्य निदर्शनस्य च अनुसन्धानं गवेषणायाम् अन्तर्निहितम् अस्ति। यत् सर्वम् उपलब्धं परन्तु अपरीक्षितम् अप्रकाशितं च भवति। तस्य अपरीक्षितस्य विषयस्य पुनः परीक्षणम् एवं अप्रकाशितस्य विषयस्य प्रकाशनं भवति अनुसन्धानस्य मुख्यं लक्ष्यं भवति। अनुसन्धानम् एकम् उद्देश्यपूर्णं भवेत्, उच्च लक्ष्य सम्बलितं भवेत्। शोधः सर्वथा उद्देश्यपूर्णः
नूतन तथ्य उपस्थापकश्च भवेत्। समस्यायाः उपस्थापनं सुव्यवस्थितम् अनुसन्धानं यथार्थ परीक्षणं च कर्तव्यम्। समस्याम् अवलम्ब्य तत्र शोधः समाधानमेव उपस्थापयति। एवं च गवेषणा एका धारा भवति यत्र तथ्यस्य मौलिक उपादानस्य च आवश्यकता वर्तते। संगृहीतानां तथ्यानां व्याख्यानं विश्लेषणं च कर्तव्यम्। एतत् सर्वम् आश्रित्य तत्र अस्माकं विश्वाल महोदयैः आलोचितम्। एवं च एषा गवेषणा एका तर्कपूर्णा प्रक्रिया भवति। तर्कबुद्ध्या विषयस्य परिशीलनम् अपि कर्तव्यम्। एवं च स्वीकृतस्य विषयस्य अथवा परिकल्पितस्य विषयस्य परीक्षणाय एतद् आवश्यकं भवति। प्रत्येकस्तरे समालोचनात्मकम् अनुसन्धानं परीक्षणं च समालोचना दृष्ट्या सत्यानुसन्धानम् एव करणीयम् अस्ति। एवं च तथ्यानुसन्धाने नूतन तथ्य आविष्करणे सर्वथा गुरुत्वं प्रदेयम्। एवं च अंतर्दृष्टेः अन्तः परिसरस्य उपसंख्यानं स्थापनं न करणीयम्। अनुसन्धानं भवति तस्य तथ्यस्य प्रमाणस्य च शृङ्खलिता पद्धति भवति। सिद्धान्तस्य विश्लेषणं पद्धतिः अनुमोदित विषयः सत्यभूतस्य तथ्यस्य परीक्षणं पंचीकरणम् एतत् सर्वं शोधस्य गभीरतां वर्धयति। एवं च समस्यायाः समाधाननिमित्तं नूतन दिशा सिद्धान्तस्य विषय विभाजन पुरस्सरं प्रतिपादनं विश्लेषणं च करणीयं भवति। एव यदा शोधकार्यम् अस्माभिः क्रियते तर्हि सर्वदा शोधपरिसरः निर्धारितः सीमितश्च स्यात्। एवं च सुपरिचित क्षेत्रं स्यात्। एवं शोधपरिसरः विषयानुगुणः अपि भवेत्। शोधपरिसरः प्रसंगानुकूलः अविकलः स्पष्टः यथा स्यात्। एवं च मुख्यलक्ष्यं प्रति तत्र उद्दिष्टः स्यात्। अतः समुचितं क्षुद्रतरं च क्षेत्रम् आश्रित्य शोधकार्यं तत्र सम्पादनीयम् अस्ति। तत्र अस्माकं विश्वालमहोदयैः यत् उक्तं तत्तु एतदेव तेषां मूलं लक्ष्यं भवति। यदा अस्माकं टाइप ऑफ रिसर्च वर्तते शोधप्रकारः वर्तते यथा एनालिटिकल रिसर्च विश्लेषणात्मकः शोधः भवति। तत्र व्याकरण क्षेत्रे कथं कुत्र विश्लेषणात्मकः शोधः भवति इत्यस्मिन् विषये तैः उक्तम्। इंटरप्रिटेशन ऑफ द इंफॉर्मेशन एंड एग्जामिनेशन ऑफ द शेप। अत्र व्याख्यानं यत् अस्ति यत् सूचना अस्माभिः प्राप्यते शास्त्रे यद् उक्तम् अस्ति तत्र सूक्ष्मतया व्याख्यानं कर्तव्यम् एवं परीक्षणं कर्तव्यम्। यथा कंपैरेटिव रिसर्च भवति तुलनात्मकः शोधः। व्याकरण क्षेत्रे तो बहुषु स्थलेषु तुलनात्मकः शोधः भवति। यथा सिद्धान्तकौमुद्याः बह्व्यः टीकाः सन्ति। तत्र बालमनोरमा तत्त्वबोधिनी अनयोः टीकयोः समीक्षात्मकम् अध्ययनम् अथवा दार्शनिकः ग्रन्थः वर्तते परमलघुमञ्जूषा वैयाकरणभूषणसारः अनयोः अपि तुलनात्मकम् अध्ययनं भवति। बहुषु स्थलेषु तुलनात्मक अध्ययननिमित्तं तत्र परिसरः वर्तते। तदनन्तरं तेन उक्तं
क्रिटिकल रिसर्च यथा तेन उक्तं समालोचनात्मकः तत्र शोधः केयरफुल अनालिसिस विथ अ टेंडेंसी टू रिव्यू दी फैक्ट्स एतदपि अतीव महत्वपूर्णं भवति एवं च व्याकरण शास्त्रे अस्य परिसरः महान् भवति। अन्तिमे यदा विश्वाल महोदयेन उक्तं एडिटिंग रिसर्च संपादनात्मकः शोधः तत्र बह्व्यः पाण्डुलिपयः व्याकरण शास्त्रे वर्तते तत्र संपादनम् अपि कर्तव्यम् अस्ति। तदनन्तरं तेन उक्तम् एक्सपेरिमेंटल यदा तथा तथ्यानुसन्धानात्मकः शोधः यथा अस्माकं तेन उक्तं भाषायाम् इति अष्टाध्यायी ग्रन्थे बहुवारं लिखितम् अस्ति। किमर्थं भाषायाम् इति तेन उक्तं तत्र एवम् अपि यदा पाणिनिना सूत्राणि प्रणीतानि पुनरपि वार्तिकस्य कानि का आवश्यकता वर्तते किमर्थं पाणिनिसूत्रेण कार्यनिर्वाहः नैव भवति तत्र एतद् विषये पाणिनेः ज्ञानं नासीत् अथवा यदा तेन उक्तं बहु एक शतवर्षानन्तरं कात्यायनेन जन्म ग्रहणं कृतं तत्र 100 वर्षाभ्यन्तरे तत्र बहवः शब्दाः नूतनाः शब्दाः भाषायां समागताः तेषां शब्दानां साधुत्वविधानाय कात्यायनेन वार्तिकानि विरचितानि एतद् विषये अपि गवेषणां कर्तुं शक्यते। उक्तं हिस्टोरिकल रिसर्च इति ऐतिहासिकः शोधः भवति इट मोस्टली डॉक्यूमेंटरी इन इट्स स्क्रिप्ट्स अस्य परिसरः अतीव महान् भवति अयमपि विषयः तत्र स्वीकर्तुं शक्यते। तत्र इंटरडिसिप्लिनरी रिसर्च भवति यथा साहित्यशास्त्रे शब्दशक्ति विषय विचारः वर्तते व्याकरणशास्त्रेपि शब्दशक्ति विचारः वर्तते अतएव इंटरडिसिप्लिनरी रिसर्च अपि भवितुम् अर्हति। एवं च मल्टीडिसिप्लिनरी रिसर्च अपि भवति यथा सृष्टि प्रक्रिया विषये व्याकरणशास्त्रे सृष्टि प्रक्रिया विषये उल्लेखः वर्तते न्यायशास्त्रे सर्वेषु दर्शनग्रन्थेषु वर्तते अतएव तत्र अयमपि विषयः तत्र शोध कार्यत्वेन ग्रहीतुं शक्यते। यथा धात्वर्थः इति विषयः वर्तते न्यायशास्त्रे मीमांसाशास्त्रे व्याकरणशास्त्रे सर्वत्र वर्तते अतएव मल्टीडिसिप्लिनरी रिसर्च अपि कर्तुं शक्यते। यथा ऑब्जेक्टिव रिसर्च भवति वस्तुभित्तिकः एवं च यथा सर्वे पर्यवेक्षणात्मकः अपि शोधः भवति व्याकरणशास्त्रेपि कः शोधः भवितुम् अर्हति। एतद् विषये विश्वाल महोदयेन अतीव विस्तृततया चर्चा कृता एवं च वैज्ञानिक तथ्यम् अपि नीत्वा तत्र शोधं कर्तुं शक्यते। यथा तेन उक्तं स्थाने अन्तरतमः इति सूत्रे मध्याकर्षण शक्ति विषय विचारः भवति तथैव तत्र शब्दः नित्यः इति यः विषयः व्याकरणैः प्रतिपादितः तत्रापि वैज्ञानिकता वर्तते। शब्द नित्यत्व विषयम् एव आश्रित्य मार्कोनी महोदयेन रेडियो इत्यस्य आविष्कारः कृतः। एवं प्रकारेण तत्र बहवः विषयाः व्याकरणशास्त्रे वर्तन्ते तान् विषयान् समाश्रित्य शोधं कर्तुम् अस्माभिः शक्यते। तत्र समयः नास्ति एतदेव उक्त्वा सर्वेभ्यः धन्यवादं च विनिवेद्य विशेषतः प्रोफेसर विश्वाल महोदयाय धन्यवादं कृतज्ञतां च विनिवेद्य विरमाम्यहम्। धन्यवादः। नितान्तं कृतकृत्याः वयम् आचार्याणाम् आशीर्वचसा वैयाकरणानाम् इदमेव लक्षणं
इदमेव प्रयोजनं भवति। अल्पेन शब्देन महतः अर्थस्य प्रतिपादनं तदाचार्यैः इदमिदानीं कृतं। निमेषेषु वा शोधस्य कथङ्कारं स्वरूपं स्यात्, कीदृशं स्वरूपं स्यात्, यद् आचार्यैः विश्वालवर्यैः उक्तं तत् संक्षेपीकृत्य आचार्यैः 5 निमेषेषु एव आचार्यैः प्रतिपादितम्। इदमेव सूत्रं भवति। अतः तादृशाः आचार्याः सकलविद्यापारङ्गताः आचार्याः तेषां चरणनलिनयोः प्रणतिततिः विनिवेद्य सम्प्रति अस्य कार्यक्रमस्य समन्वयकान् रविवासरे कः खलु विषयः कश्च वक्ता, ततः सर्वेषां औपचारिकं कार्तज्ञम् उक्त्वा च शान्तिमन्त्रेण सभामिमां समापयन्तु इति आचार्याः षडङ्गिवर्याः। मान्याः आचार्य विश्वाल महोदयैः कृतकृतार्थाः वयम्। किशोरचन्द्र पाढीवर्यैः अपि पातिताः वयम्। शब्दशास्त्रमुदरीकृत्य कियन्तः विषयाः सन्ति, इदानीं यावत् यत् शोधकार्यं प्रवृत्तं मन्ये बिन्दुमात्रमपि न जातम्। अतः अद्य अस्माकं कृते पुण्यमयः दिवसः। ये छात्राः सन्ति, ये इदानीं नवीनतया एव शोध कार्यार्थं छात्रान् प्रोत्साहयन्ति मार्गदर्शकाः, तेषां सर्वेषां कृते विशालः मार्गः आचार्यैः प्रदर्शितः वितरामि। आचार्य हरिकृष्ण सत्पथि महोदयाः ते तु दृढसङ्कल्पाः शास्त्रवृक्षतुल्याः, तेषां चरणकमले उषित्वा इदानीम् अस्माकं यात्रा प्रचलति। अतः तेषां चरणकमले अपि पुनः पुनः धन्यवादवाक्यं पुष्पं समर्पयामि। दुर्गाशरणरथ महोदयाः नान्दीपाठं कुर्वन्ति, तत्र अध्वर्युकार्यं निर्वाहयन्ति अस्माकम् आचार्यः युवानः विद्वांसः प्रियव्रत महोदयाः। प्रियव्रत महोदयानां कार्येण सर्वे सन्तुष्टाः। तेषां कृते आचार्य प्रशांत कुमार महलाधीर संत कांत प्रशान्तः इमे भवन्ति। धन्यवादः। पुष्पाणि व्याह्रियन्ते अन्ये च काश्मीरतः प्रारभ्य कन्याकुमारीं यावत्, मुम्बईतः प्रारभ्य अस्माकम् उत्कलप्रदेशं यावत् ये विद्वांसः अत्र संयुक्ताः सन्ति, संयोजिताः सन्ति, पुनः पुनः अस्माकं प्रति श्रद्धां प्रकटय एव आगच्छन्ति, तेभ्यः सर्वेभ्यः, नारायण महोदय केरलतः सन्ति, शिवप्रसाद अस्ति, धनंजय महोदय दिल्लीतः सन्ति, सरिता शर्मा दिल्लीतः सन्ति, रथिन महोदय कोलकातातः सन्ति, गौरप्रिया महोदय मैडम सन्ति, सर्वे सन्ति। सर्वेभ्यः एव एकेन वाक्येन धन्यवादवाक्यं व्याहरामि। आचार्याः आगच्छन्तु। आगामिनि भानुवासरे वयं तावत् भाषाविज्ञानम् उदरीकृत्य NCERT इति संस्थायाम् आचार्यत्वेन कार्यं कुर्वन्ति जतीन्द्रमोहन मिश्र महोदयाः। ते महोदयाः आगत्य अत्र उपस्थापयिष्यन्ति संस्कृतभाषा भाषाविज्ञानं च इति। एतदर्थं वयम् अपेक्ष्यमाणाः। तेषाम् आचार्याणां मुखारविन्दात् आगामिनि भानुवासरे वयं श्रोष्यामः। इदानीं शान्तिपाठस्य कालः समागतः। आचार्य उमाकान्त पण्डा महोदय समारुध्यन्ते। तावत्पर्यन्तम्। ओम देहो शांति, अंतरिक्षं शांति, पृथिवी शांति, रापः शांति, ओषधय शांति, वनस्पतय शांति, विश्वे देवा शांति, ब्रह्म शांति, सर्वं शांति, शांतिरेव शांति, सामा शांतिरेधि। ओम शांति शांति शांति। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांति। ओम धन्यवादाः आचार्य उमाकान्त पण्डा महोदय। पुनः सप्ताहव्यापिनी प्रतीक्षा, तदनन्तरं भाषाविज्ञानमुदरीकृत्य वयं श्रोष्यामः। इदानीम् अयं कालः समागतः यत्तावत् संस्कृतज्ञानां कालः।
अधित शास्त्राणां कालः विश्व कल्याणार्थम् आगच्छन्तु वयं सर्वे मिलित्वा सामूहिक प्रार्थनां करिष्यामः। सर्वे अनम्यूट कुर्वन्तु। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भवेत् मा कश्चित् अभाग्यभाग् भवेत्। शान्ति शान्ति जयतु भारतम जयतु सुतम। संस्कृत माता की जय। सर्वेभ्य नमो नमः। आगामिनि भानुवासरे आचार्याणां पाठिवर्याणाम् आशीर्वादं प्राप्तुं जतीन्द्र मोहन मिश्र महोदयानां व्याख्यानं श्रोतुम् आचार्याणां हरे कृष्ण सत्पथि महोदयानाम् उद्बोधनं श्रोतुं पुनः मिलामः आगामिनि भानुवासरे साक्षात् चतुर्वादने। सर्वेभ्यः नमो नमः। विशेषतया बनमाली विश्वाल महोदयेभ्यः नमो नमः।